चेतो ज्योतिरन्तरमिदं प्रजासु यस्मानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्गमस्तु येनेदं भूतं भुवनं भविष्यपरिगृहीतमभितेन सर्वं येन जिज्ञासायते सतहोता तन्मे मनः शिवसङ्गमस्तु सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुकारतिरस्वादिव जन्मनुज्ञाने नीयते विश्वविवादिन इवादिपदिकं जगदिकां तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओम सहस्रशीर्षा पुरुषः।